प्रणम्यं शीर्षादेवं गौरीपुत्रविनायकं भक्तवासं स्मरे नित्यम् आयुकामार्थसिद्ध्यर्थे। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं कृष्णपिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विक्टमेव च सप्तविघ्नराजं च धूम्रवर्ण तथा ष्टोमं नवमं बालचन्द्रं च दशमं तु गजानन एकादशे गणपति द्वादशे गजकर्णक द्वादशे तानि नामानि त्रिसन्ध्यं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लप्ते विद्या धनार्थी लप्ते धनं पुत्रार्थी लप्ते पुत्रान् मोक्षार्थी लप्ते गतिं जपेन् गणपतिस्तोत्रं षड्भिमास्य फलं लभेत् संवत्सरं सिद्धिं च लप्ते नात्र संशयो अष्टाभ्यो ब्राह्मणेभ्यो लिखित्वा च समर्पया तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादन। ओम गम गणेश्वराय नमः। सिद्धि प्रवर्तनाथनाय नमो नमः। महादेव।